नमस्कार मित्राणि, शुभसन्ध्या। संस्कृत अस्माकं प्राचीनतमा भाषा वर्तते। अतः प्राचीनकाले या पद्धतयः आसन् इदानीं ताः पद्धतयः न सन्ति। अतः अद्य वयं चर्चां कुर्मः प्राचीनविधि पुनश्च नवीनविधीनां सम्पर्के। पुनश्च भण्डारकरपद्धतिविषये अपि वयम् अद्य चर्चां कुर्मः। जानीमः भण्डारकरपद्धतिः इत्युक्ते किं, भण्डारकरपद्धतेः के दोषाः सन्ति, के गुणाः सन्ति, एतेषु सर्वेषु विषयेषु वयं चर्चां कुर्मः एव। यदि भवन्तः OSSTT पुनश्च CHT निमित्तं सिद्धतां कुर्वन्ति तर्हि भवतां कृते सत्रमिदम् अत्यन्तं महत्त्वपूर्णमेव वर्तते। अद्य चर्चां कुर्मः भाषाशिक्षणविधीनां सम्पर्के, यत्र प्रथमभागे अस्माकं बिन्दुः अस्ति भण्डारकरपद्धतिः एव। भवन्तः इदानीं पर्यन्तं यदि अस्माकं यूट्यूब् चैनल् सब्स्क्रैब् न कृतवन्तः तर्हि सब्स्क्रैब् कुर्वन्तु, येन भवन्तः कक्षासूचनां प्राप्तुम् अर्हन्ति। पुनश्च प्रत्यहम् अस्माकं मोक् टेस्ट् भवति, पुनश्च प्राक्टीस् सेट् भवति, तस्यापि लिङ्क् प्राप्तुमपि अर्हन्ति। फेस्बुक्तः अपि भवन्तः सूचनां प्राप्तुम् अर्हन्ति। फेस्बुक्तः शीघ्रमेव भवन्तः सूचनां प्राप्स्यन्ति। संस्कृत मीडियम् एव भवति, फेस्बुक् इति पेज् इत्यस्य नाम एव अस्ति। टेलिग्राम् मध्ये भवन्तः प्रवेष्टुम् अर्हन्ति। संस्कृतशिक्षणम् इति टेलिग्राम् चैनल् इत्यस्य नाम एव अस्ति। ततः अपि भवन्तः PDF प्राप्तुम् अर्हन्ति। इदानीं पर्यन्तं यदि सब्स्क्रैब् न कृतवन्तः सब्स्क्रैब् अपि कुर्वन्तु। भाषाशिक्षणविधीनां सम्पर्के यत्र वयं चर्चां कुर्मः तत्र पद्धतिद्वयं भवति, यथा प्राचीनविधिः पुनश्च नवीनविधिः। एवं प्रकारेण अस्माकं पद्धतिद्वयमेव अस्माकं भाषाशिक्षणपद्धतिद्वयमेव अस्माकं समाजे सम्प्रति वर्तते एव। एकमस्ति अस्माकं प्राचीनतमविधिः, अन्यमेकमस्ति नवीनविधिः। पश्यन्तु, प्राचीनविधिमध्ये काः काः विधयः वर्तन्ते। प्राचीनविधिषु परम्परागतविधिः अस्ति एका, द्वितीया अस्ति मौखिकविधिः, तदनु अस्ति पारायणविधिः, पुनश्च प्रश्नोत्तरविधिः, कथाकथनविधिः, व्याख्याविधिः, अन्ते अस्ति भण्डारकरविधिः। सर्वेषु विधिषु एव सामान्यरूपेण चर्चां कुर्मः एव। परम्परागतविधिः इत्युक्ते अत्र पारम्परिकगुरुकुलेषु या पद्धतिः आसीत् सा एव पद्धतिः परम्परागतपद्धतिः। यथा गुरुकुलेषु तत्र शिक्षकः किं पाठयन् आसत्, तत्र साहित्यम् इत्युक्ते तत्र रघुवंशः, मेघदूतम्, एते सर्वे साहित्यिकविषयाः आसन्। व्याकरणम् इत्युक्ते अमरकोशः, अष्टाध्यायी, पाणिनीय अष्टाध्यायी, एते विषयाः तत्रैव आसन्। अतः सा पद्धतिः आसीत् पारम्परिकपद्धतिः। मौखिकविधिः इत्युक्ते मौखिकरूपेण शिक्षादानं तदा सम्पूर्णमौखिकरूपेण आसीत्। वेदः मौखिकरूपेण प्रचलनमेव, तत्र लेखनस्य व्यवस्था न आसीत् एव। शिक्षकः तत्र वदति, अर्थात् गुरुः वदति, अनन्तरं छात्राः तत् श्रुत्वा मौखिकरूपेण वारं वारं गानं कृत्वा रटनं कृत्वा तस्य एव अभ्यासं कुर्वन्तः आसन्। सा आसीत् मौखिकविधिः इति। तदनु आसीत् पारायणविधिः। पारायणं यथा नाम भवन्तः द्रष्टुम् अर्हन्ति, अमरकोशस्य पारायणं नाम प्रत्यहं तत्र पाठशालासु शिक्षकस्य पुरतः छात्रः उपविश्य पारायणं करिष्यन्ति। अमरकोशस्य प्रथमाध्यायस्य पारायणं, सम्पूर्णमहाभाष्यं पारायणम्। एवं प्रकारे यथा वयम् इदानीं कुर्मः, रामायणपारायणं भवति अथवा रामचरितमानसस्य पारायणं भवति, तथैव उपविश्य छात्रः सामूहिकरूपेण पारायणव्यवस्था आसीत्, सा आसीत् पारायणविधिः। प्रश्नोत्तरविधिः इत्युक्ते एतावत्पर्यन्तं लेखनस्य व्यवस्था नास्ति। प्रश्नोत्तरविधिमध्ये किं भवति, शिक्षकः नाम तत्र प्रश्नं पृच्छति, छात्रः केवलम् उत्तरं ददाति, एतदस्ति प्रश्नोत्तरविधिः। तदुपरान्तं कथाकथनविधिः। कथाकथनविधिमध्ये शिक्षकः कथामाध्यमेन एव छात्राणां मनोरञ्जनं करोति, छात्रान् पाठयति, हितोपदेशं ददाति। यथा पञ्चतन्त्रकथा अस्ति। पञ्चतन्त्रकथामध्ये किं भवन्तः द्रष्टुम् अर्हन्ति, पञ्चतन्त्रकथामध्ये तत्र शिक्षकः तत्र गुरुः हितोपदेशं पाठयति, किन्तु कथामाध्यमेन। तदुपरान्तं अस्ति एव व्याख्याविधिः। व्याख्याविधिमध्ये किम् अस्ति, व्याख्याविधिमध्ये विषयस्य व्याख्या भवति। यथा हयर्वट् इति सूत्रस्य हल् इति सूत्रस्य व्याख्या भवति, सा एव पद्धतिः आसीत्, सा विधिः एव आसीत् व्याख्याविधिः। अन्ते अस्ति भण्डारकरविधिः, यस्य विषये वयं सम्प्रति चर्चां कुर्मः। अत्यन्तं महत्त्वपूर्णविधिः वर्तते एव। तः एव आसन् अस्माकं प्राचीनविधयः एव। सम्प्रति नवीनविधीनां विषये एकवारं पश्यन्तु, काः काः नवीनविधयः वर्तन्ते। प्रारम्भिकसमये अस्ति प्रत्यक्षविधिः, तदुपरान्तं अस्ति पाठ्यपुस्तकविधिः, विश्लेषणात्मकविधिः, संयुक्तविधिः अथवा समाहारविधिः। एवं प्रकारेण नवीनविधिः अपि चतुर्षु भागेषु विभक्तः भवति एव। अस्तु, सम्प्रति अग्रे पश्यामः एव भण्डारकरपद्धतिविषये एव पश्यामः। इदानीं पश्यन्तु, अस्माकं भारते
काः काः पद्धतयः सन्ति एव। यथा प्रारम्भिकसमये अहं प्राचीनविधीनां विषये दर्शितवान्। प्राचीनविधिषु नवविधयः सन्ति, नूतनविधिषु चत्वारविधयः सन्ति। सम्प्रति काः काः पद्धतयः अथवा काः काः विधयः एव शिक्षादानक्षेत्रे प्रचलन्ति। प्रारम्भिकसमये अस्ति अनुवाद व्याकरण अनुवादपद्धतिः, यत् भण्डारकरपद्धतिः इति उच्यते, सा पद्धतिः प्रचलति। प्रत्यक्षपद्धतिः अपि प्रचलति, परोक्षपद्धतिः अपि चलति। प्रत्यक्षपद्धतिः चलति अस्माकं गद्यशिक्षणे, परोक्षपद्धतिः चलति पद्यशिक्षणे। आरोह अवरोह पद्धतिद्वयं चलति व्याकरणशिक्षणे, अन्वयपद्धतिः अपि प्रचलति पद्यशिक्षणे। अतः एताः पद्धतयः एव इदानीम् अस्माकं संस्कृतशिक्षाक्षेत्रे सम्पूर्णभारते एव दृश्यते। अद्य अस्माकं चर्चायाः बिन्दुः अस्ति एव केवलम् एतेषु विधिषु एव चर्चां वयं कुर्मः नाम समये समये, किन्तु अद्य अस्माकं यः चर्चायाः बिन्दुः अस्ति तद् भवति अस्माकं व्याकरण अनुवादपद्धतिः अथवा व्याकरण अनुवादविधिविषये, यस्य नाम अस्ति भण्डारकरपद्धतिः। भारतीयशिक्षाव्यवस्थाम् एकवारं पश्यन्तु। भारतीय अस्माकं शिक्षाव्यवस्था भवति अतीव प्राचीनतमा शिक्षाव्यवस्था एव। यस्मिन् समये सम्पूर्णविश्वे जनाः नाम शिक्षाविषये येषां ज्ञानं नासीत्, तस्मिन् समये अस्माकं भारते शिक्षादानपद्धतिः अर्थात् गुरुकुलपरम्परा एव आसीत्। प्रारम्भिकसमये अस्माकं भारतीयप्राचीनमठेषु मन्दिरेषु एव परम्परागतविधिद्वारा शिक्षादानं प्रचलन् आसीत् एव। इदानीं ताः संस्थाः टोल् संस्थारूपेण एव प्रसिद्धाः सन्ति। पूर्वं याः संस्थाः किम् आसीत्, प्राचीनमन्दिरेषु मठेषु एव शिक्षादानपरम्परा आसीत्, किन्तु इदानीं ताः संस्थाः टोल् संस्था नाम्ना अपि प्रसिद्धाः सन्ति एव। एतत्तु एका पद्धतिः अस्ति। अन्य एकः प्रकारः आसीत् आङ्ग्लमाध्यमेन शिक्षणं। यदा नाम आङ्ग्लसर्वकारः अत्र शासनभारं स्वीकरोति, तस्मिन् काले ते आङ्ग्लमाध्यमेन शिक्षणस्य एव प्रारम्भं कुर्वन्ति एव। ततः पूर्वं किम् आसीत्, आङ्ग्लसर्वकारस्य आगमनात् पूर्वं प्राचीनमठेषु मन्दिरेषु एव शिक्षादानपरम्परा आसीत्। यथा काशीमन्दिरे शिक्षादानव्यवस्था तथैव व्यवस्था आसीत्। किन्तु यदा आङ्ग्लसर्वकारः आगच्छति तस्मिन् समये आङ्ग्लमाध्यमेन एव शिक्षणव्यवस्थायाः आरम्भं कुर्वन्ति। तस्य कारणं किं, तत्सर्वं भिन्नं वर्तते एव। अतः प्रथमतया आङ्ग्लविद्यालयानाम् आरम्भः लोर्ड् बङ्गाल् राज्ये एव करोति। तत्र वर्षः भवति 1783 तमवर्षे एव। तदनन्तरं 30 आङ्ग्लविद्यालयानां भारतवर्षे आरम्भः भवति। प्रारम्भिकसमये कोल्कतायाम् एकमेव आङ्ग्लविद्यालयः भवति, लोर्ड् मेकाल् महोदयस्य चिन्तनानुगुणं भवति। परवर्तिकाले ते सम्पूर्णभारतवर्षे 300 इत्युक्ते 300 आङ्ग्लविद्यालयानां प्रारम्भं कुर्वन्ति एव। ततः पूर्वमेव अस्माकं भारते विद्यालयपरम्परा आसीत् एव। प्राचीनगुरुकुलेषु शिक्षादानं तत्र प्रचलन् आसीत् एव। यदा ते नाम आङ्ग्लविद्यालयानाम् आरम्भं भारते कुर्वन्ति, तदा तु आङ्ग्ल अस्माकं कृते सम्पूर्णरूपेण नूतनम् आसीत् एव। यतोहि ततः पूर्वम् अस्माकं मनसि एव केवलं संस्कृतम् अथवा अन्यप्रान्तीयभाषा एव आसन्। किन्तु ते यदा आङ्ग्लभाषां भारते प्रारम्भं कृतवन्तः, तस्मिन् समये ते दृष्टवन्तः जनाः अथवा छात्राः आङ्ग्लभाषाम् अवगन्तुं न पारयन्ति। अतः तस्मिन् समये किं कृतवन्तः, ते व्याकरण अनुवादपद्धत्याः प्रारम्भं कृतवन्तः। इत्युक्ते ट्रान्स्लेशन् मेथड् ते प्रारम्भं कृतवन्तः। सम्पूर्णभारते ट्रान्स्लेशन् मेथड् द्वारा कथं छात्रान् पाठयामः, तदर्थं ते व्याकरण अनुवादपद्धतिम् आरम्भं कृतवन्तः। कथं व्याकरण अनुवादपद्धतिः भण्डारकरपद्धतिः नाम्ना प्रसिद्धः भवति, अग्रिमसमये पश्यामः एव। 1835 तमवर्षस्य लोर्ड् मेकाल् द्वारा विकसितशिक्षापद्धतिः भवति, पद्धतिः भवति अस्माकं व्याकरण अनुवादपद्धतिः। 18 शताब्द्याम् एव अस्माकं भारतीयशिक्षाक्षेत्रे महत् परिवर्तनं भवति। तदेव तस्य मुख्यकारणम् आसीत् लोर्ड् मेकाल् महोदय एव। लोर्ड् मेकाल् महोदयद्वारा विकसितशिक्षापद्धतिः एव अस्माकं व्याकरण अनुवादपद्धत्याः आरम्भः भवति। एतस्य प्रारम्भः भारते प्रारम्भिकसमये डॉक्टर् रामकृष्णगोपाल् भण्डारकर महोदय एतस्य विधेः एव प्रारम्भं करोति। अतः तस्य नाम्ना एव एतस्य संस्था नाम एतस्य विधेः नाम भवति भण्डारकरविधिः इति। यतोहि एतस्य पूर्वम् आङ्ग्लजनाः कृतवन्तः, अतः एतस्य नाम किं भवति भारते, भण्डारकरविधिः इति। यतोहि भण्डारकरमहोदयः एतस्याः विधेः एव भारते प्रारम्भं करोति। यथा वयं द्रष्टुं पारयामः, प्रत्येकस्य नगरस्य नाम अपि तथैव अस्ति। परवर्ती बिन्दुं पश्यन्तु, व्याकरण अनुवादविधिविषये डॉक्टर् रामकृष्णगोपाल् भण्डारकर महोदय अपि पुस्तकद्वयमपि रचयति।
नाम गोपालकृष्णमहोदयः रामगोपालभण्डारकरमहोदय इतोपि पुस्तकद्वयमपि रचयति। एकस्य नाम अस्ति मार्गोपदर्शिका, अन्य एकपुस्तकस्य नाम अस्ति संस्कृतमन्दिरान्तप्रवेशिका इति। पुस्तकद्वयं रचयति। प्रथमं पुस्तकमस्ति मार्गोपदर्शिका, द्वितीयमस्ति संस्कृतमन्दिरान्तप्रवेशिका। एवं प्रकारेण पुस्तकद्वयमेव अस्माकं तस्मिन् काले ते प्रकाशनं कुर्वन्ति एव। पाश्चात्यशिक्षापद्धत्याः प्रभावः अत्र दृश्यते, संशयः नास्ति। यतोहि मेकल् द्वारा नाम प्रचलितशिक्षायाः अत्र प्रारम्भं भवति, अतः पाश्चात्ये भवति। वैदेशिकानां शिक्षापद्धतिमेव अत्र प्रचलति, अतः व्याकरण अनुवादपद्धतिः अथवा भण्डारकरपद्धत्याम् अत्र पाश्चात्यशिक्षा एव अधिकाधिकः दृश्यते। कथं ते पाठयन्तः आसन्? एतत् भण्डारकरपद्धत्याः परिभाषा एव भवति। संस्कृतात् आङ्ग्लभाषां पुनश्च आङ्ग्लभाषातः संस्कृतम् अनुवादः करणीयः। यदि विषयः अत्र शिक्षकः अस्ति, आङ्ग्लशिक्षकः पाठयिष्यति, अतः सः तु न जानाति एव, अतः सः किं करोति? प्रारम्भिकसमये संस्कृतं किञ्चित् पठति, संस्कृतात् आङ्ग्लभाषां प्रति अनुवादं करोति, पुनः आङ्ग्लभाषातः संस्कृतम् अनुवादं करोति। एषा एव पद्धतिः आसीत् एतस्य मुख्यमेव। कथं ते पाठयन्तः आसन् इत्युक्ते संस्कृतात् आङ्ग्लभाषा, आङ्ग्लभाषातः पुनश्च संस्कृतं प्रति गमनमेव। अनेन किं भवति? अनुवादं भवति। अनेन संस्कृतस्य अनुवादम् अभवत् आङ्ग्लभाषां प्रति। छात्राणां सुकराय इदानीं पुनश्च आङ्ग्लतः सरलसंस्कृतं प्रति अनुवादः। एवं प्रकारेण ते व्यवस्थां कृतवन्तः एव। इतोपि एतस्यां विधिविषये शिवराम आप्टे इति महोदयः, इत्युक्ते भण्डारकरपद्धतिविषये शिवराम आप्टे महोदय इतोपि एकं पुस्तकं लिखितवान्, यस्य नाम अस्ति स्टूडेण्ट् गैड् टु संस्कृत कम्पोजिशन्। इत्युक्ते शिवराम आप्टे महोदय अपि एतस्यां पद्धत्यां विषये अपि ज्ञात्वा अत्यन्तम् आनन्दितः अभवन्। पुनश्च ते अपि एकं पुस्तकमपि रचितवन्तः। पद्धत्या अनुगुण कण्ठस्थीकरणस्य अपेक्षया बोधशक्तेः जाग्रता करणीयम्। एतस्य मुख्यं किम् आसीत्? कण्ठस्थीकरणस्य अपेक्षया तेषां लक्ष्यं किम् आसीत्? बोधशक्ति। पूर्वम् अस्माकं किम् आसीत्? अत्र भवन्तः द्रष्टुमर्हन्ति, प्राचीनपद्धतिः आसीत् एव। अत्र पश्यन्तु, पूर्वम् एतावत्पर्यन्तम् अस्माकं किम् आसीत्? सर्वत्र कण्ठस्थीकरणस्य व्यवस्था आसीत्। प्रायतः परम्परागतविधिः भवतु, मौखिकविधिः, पारायणविधिः, प्रश्नोत्तर, अत्र केवलम् एव कण्ठस्थीकरणस्य एव लक्ष्यमेव आसीत्। किन्तु भण्डारकरपद्धत्यां किम् आसीत्? कण्ठस्थीकरणस्य अपेक्षया बौद्धशक्तेः विकासः, छात्राणां कल्पनाशक्तेः विकासः, तदर्थम् अत्र अधिकाधिकप्रयासः आसीत् एव। विधिद्वारा प्रारम्भे संस्कृतव्याकरणपाठस्य उदाहरणेन सह व्याख्या भवति। व्याकरणनियमस्य पर्याप्तरूपेण अभ्यासं कारयति, अनन्तरम् अभ्यासाय अपि नूतनशब्दाः ददाति। इत्युक्ते अत्र सोपानत्रयं। प्रारम्भिकसोपाने किं भवति? उदाहरणेन सह व्याख्यां कारयति। प्रारम्भिकसमये उदाहरणानि ददाति, उदाहरणात् परम् एव तस्य व्याख्यां करोति। पुनश्च नियमानां पर्याप्तरूपेण अभ्यासं कारयति, अन्ते गत्वा एव शब्दानाम् अभ्यासः नूतनशब्दानां कृते पुनश्च नाम सहायतां करोति। इत्युक्ते नूतनशब्दानाम् अभ्यासाय नूतनशब्दाः ददाति। अनुवादशिक्षणविधिविषये यदि भवन्तः ज्ञातुम् इच्छन्ति, अनुवादशिक्षणविधिः 4 भागेषु विभक्तः अस्ति। किञ्चित् धातव्यः विषयः एषः वर्तते। अनुवादशिक्षणविधि, अनुवादशिक्षणम् उभयं भिन्नं भिन्नम् अस्ति एव। अनुवादशिक्षणविधिः इत्युक्ते ट्रान्स्लेशन् मेथड् अस्ति, एषा 4 भागेषु विभक्तः एव। किन्तु अनुवादशिक्षणम्, अनुवादशिक्षादानं तद् द्वयं भवति। केषुचित् स्थानेषु 3 इति अपि लिखितं भवति। यदि भवन्तः द्रष्टुम् इच्छन्ति तर्हि ओडिशासर्वकारपक्षतः प्रकाशितं पुस्तकमस्ति, संस्कृतशिक्षादानपद्धति प्रकाशकः माध्यमिकशिक्षापरिषत् ओडिशा। तत्र पृष्ठसङ्ख्या 100 अस्ति। तत्र 3.4.1 एवं लिखितम् अस्ति। 3.4.1 मध्ये एव तत्र उल्लिखितः अस्ति अनुवाद शिक्षणं द्विविधम्। एकमस्ति अक्षरानुवाद, अन्यमेकमस्ति अनुकरण अनुवाद। केषुचित् स्थानेषु त्रिविधम् अपि लिखितम् अस्ति, अत्र भावानुवाद इति अस्ति। एतत् किम् अस्ति? व्याकरण अनुवादपद्धत्याः अनुवादपद्धत्याः भागः अस्ति। कथं व्याकरण अनुवादं नाम कथं ट्रान्स्लेशन् मेथड् द्वारा वयं छात्रान् पाठयामः, तदेव एतद् अस्ति।
मातृभाषा विधि अर्थात इत्युक्ते भवन्तः विषयान् यदि पाठयितुम् इच्छन्ति चेत् मातृभाषा विधिद्वारा पाठयितुम् अर्हन्ति। नाम इङ्ग्राजि विषयः अस्ति तत्र इङ्ग्राजि विषयं साक्षात् मातृभाषाद्वारा परिवर्तनं कृत्वा पाठयितुम् अर्हति। एषा पद्धतिः अस्ति मातृभाषा विधिः इति। तदुपरान्तः अस्ति अर्थात् संस्कृतं पाठयितुम् इच्छन्ति यथा उत्कले संस्कृतं पाठयन्ति, सम्पूर्णसंस्कृतं संस्कृते न पाठयन्ति, संस्कृतं मातृभाषाद्वारा एव परिवर्तनं कुर्वन्ति, मातृभाषाद्वारा एव तस्य अर्थं नाम वदन्ति। अतः मातृभाषाविधिः एका पद्धतिः अस्ति। पुस्तकविधिः इत्युक्ते पुस्तकानां सहायताद्वारा केवलं तत्र पुस्तके किं करिष्यति, केचन कष्टशब्दाः एव दास्यति, तेषां कष्टशब्दानामेव अर्थं तत्र वदिष्यति, अनेन पद्धतिद्वारा एव चालयिष्यति। अतः सा अस्ति पुस्तकविधिः इति। परवर्ती समये अस्ति दुभाषीयविधिः इति। दुभाषीयविधिः इत्युक्ते भाषाद्वयं प्रति एव कन्वर्ट् करणीयम्। अर्थात् मम शिक्षकः यः अस्ति सः किं करोति, सम्पूर्णरूपेण आङ्ग्लशिक्षकः अस्ति, किन्तु पाठयितुम् अत्र आगतवान् संस्कृतशिक्षकरूपेण। अतः सः किं करोति, भाषाद्वयं प्रति परिवर्तनं करोति। प्रारम्भिकसमये संस्कृतम् आङ्ग्लभाषां प्रति ट्रान्स्लेशन् करोति, अनन्तरम् आङ्ग्लभाषातः पुनश्च संस्कृतं प्रति ट्रान्स्लेशन् कृत्वा एव अस्मान् पाठयति। अथवा अस्ति सः संस्कृतज्ञः किन्तु ओडियां न जानाति, ओडिशाप्रदेशे उद्योगं प्राप्तवान्, अतः सः संस्कृतविषयं किं करोति, प्रारम्भिकसमये आङ्ग्लभाषां प्रति ट्रान्स्लेशन् करोति, आङ्ग्लभाषातः एव पुनश्च ओडियाभाषां प्रति ट्रान्स्लेशन् करोति। एषा पद्धतिः अस्ति दुभाषीयपद्धतिः दुभाषीयविधिः इत्युक्ते अत्र भाषाद्वयस्य एव कार्यं चलति। अन्ते अस्ति तुलना एवं अनुवादविधिः च। अत्र तुलनां भवति पुनश्च ट्रान्स्लेशन् अपि भवति। तुलना इत्युक्ते संस्कृतसाहित्यस्य पुनश्च आङ्ग्लसाहित्येन सह एव तुलनां भवति, कस्य उत्कृष्टरचना अस्ति, अनन्तरम् अनुवाद ट्रान्स्लेशन् भवति। अतः एवं प्रकारेण अनुवादशिक्षणविधिः किम् अस्ति अस्माकम् इत्युक्ते पाठनाय अनुवाद इत्युक्ते व्याकरणगत अनुवादम् अत्र न भवति, केवलं विषयपाठनाय, गद्यं पाठनाय, पद्यं पाठनाय यत् अनुवादशिक्षणविधिः अस्ति तत् चतुर्विधं वर्तते एव। सम्प्रति पश्यन्तु अनुवादपद्धत्याः के गुणाः सन्ति तेषां सम्पर्के सामान्यरूपेण चर्चां कुर्मः एव। अनया पद्धत्या स्थूलतः सूक्ष्मं प्रति, सरलतः कठिनं प्रति, ज्ञाततः अज्ञातं प्रति तथा च मनोवैज्ञानिकनियमान् विषये ध्यानं दातव्यम्। स्थूलतः सूक्ष्मम् अर्थात् स्थूल इत्युक्ते वयं वक्तुं पारयामः उदाहरणं, सूक्ष्मम् इत्युक्ते केवलं नियमः एव। यथा विषयाणाम् उदाहरणं दातव्यं बहु कष्टं भवति। अर्थात् यदि कश्चन शब्दः अस्ति भयङ्करः इति, एकः शब्दः अस्ति चिन्तयन्तु भयङ्करः इति, इदानीं भयङ्करशब्दस्य अर्थं भवन्तः छात्राणां पुरतः कथं स्थापयिष्यन्ति इत्युक्ते भयङ्करशब्दस्य अर्थं भवन्तः कथं वदिष्यन्ति, तदर्थं भवन्तः किं कुर्वन्ति, एकम् उदाहरणं स्वीकुर्वन्ति। राक्षसः भयङ्करः, तस्य एकं चित्रम् आनीय स्थापयन्ति। अन्यथा कथं वदन्ति, रात्रिः भवति तदा विद्युत् न भवति, तस्मिन् काले एकः शृगालः आगच्छति, सः अतीव, तदनन्तरं छात्राः वदन्ति सः अतीव भयङ्करः भवति, अथवा रात्रिः भयङ्करः आसीत्, एवं प्रकारेण उदाहरणानि ददन्ति। अतः उदाहरणं किम् अस्ति, स्थूलमेव अस्ति, अर्थात् बृहत्कायम्। उदाहरणसङ्ग्रहम् अत्यन्तं सरलं कार्यं न भवति, किन्तु सूक्ष्मं किम् अस्ति, केवलं विषय उपस्थापनम् अत्यन्तं सूक्ष्मकरकार्यं भवति। अतः स्थूलतः सूक्ष्मं प्रति नाम ट्रान्स्लेशन् कृत्वा तस्य विषयस्य सारांशं प्रारम्भिकसमये वक्तव्यम्, अनन्तरं विषयं प्रति गन्तव्यम्। इत्युक्ते यदि भवन्तः दशमश्रेणीकक्षायाः एकं विषयः अस्ति सुशिष्य उपमन्यु इति प्रथमपाठः अस्ति, तं पाठं छात्रान् पाठयितुम् इच्छन्ति, विषये तेषां ज्ञानं नास्ति, अतः तेषां कृते किं कः अपि आगत्य नाम सम्पूर्णविषयम् उक्त्वा गन्तुम् अर्हति एव संस्कृतेन पुस्तकं पठित्वा, किन्तु तस्य सारांशं प्रारम्भिकसमये भवन्तः वदन्ति मातृभाषया, अनन्तरं विषयप्रवेशं कुर्वन्ति। अतः तदेव अस्ति स्थूलतः सूक्ष्मं प्रति, उदाहरणतः नियमं प्रति, सरलात् कठिनं प्रति। सरलं किम् अस्ति इत्युक्ते सरलं किम् अस्ति, सरलं छात्राणां कृते भवति उदाहरणानां दर्शनं, कथाश्रवणं। यथा माध्याकर्षणविषये शिक्षकः पाठयति, इदानीं कश्चन शिक्षकः अस्ति आर्यभट्टस्य माध्याकर्षणविषये पाठयति, सः तत्र माध्याकर्षणविषये किं करोति, कठिनं तत्र पृथिवीतः कश्चन किमपि वस्तुं यदि उपरि क्षिपति चेत् ततः सः वस्तु पुनश्च अधो आगच्छति, एतद् वक्तव्यं, चित्रादिकं करणीयं, पुस्तकविषये ज्ञानप्रदानम् अत्यन्तं कष्टम् अस्ति। किन्तु सरलं छात्राणां कृते किम् अस्ति,
एकं छात्रम् अग्रे आह्वयति, स छात्रः अग्रे आगच्छति, अनन्तरम् एकं शिलाखण्डं तस्य हस्ते ददाति, वदति उपरि क्षिपतु, यावत् शक्तिः अस्ति तावत् उपरि क्षिपतु, अनन्तरं सः उपरि क्षिपति, अनन्तरं सः अधः पतति, अनन्तरं सः वदति एतत् किमभवत्, सरलम् अभवत्, छात्राणां ज्ञानं सरलरूपेण प्राप्तम् अभवत्। कठिनम् इदानीं किमस्ति, विषय अवबोधनम् इदानीं, तथैव सः वदति आर्यभट्टः अपि तथैव बहुकालात् पूर्वम् एतस्मिन् विषये माध्याकर्षणशक्तिविषये उक्तवान् इति। ज्ञाततः अज्ञातं प्रति ज्ञातः उदाहरणं भवति, उदाहरणद्वारा अज्ञातं तेषां यद् विषयः अस्ति तत्रैव नयति। यथा माध्याकर्षणशक्तिविषये यथा उक्तवान् तथैव अपि ते बहु किमपि वक्तुमपि पारयति एव। एवं प्रकारेण छात्राणां ज्ञानस्य वर्धनं कर्तुमपि अर्हति। अतः एते सर्वे भवन्ति एतस्य विधेः गुणाः भवन्ति एव। काठिन्यनियमान् परित्यक्त्वा सरलवर्गीकरणं प्रस्तुतं करोति। शिक्षकः एतस्मिन् स्थाने इतोपि किं करोति, काठिन्यनियमान् परित्यज्य, ये कष्टनियमाः सन्ति तान् अपि परित्यजति, तस्य सरलवर्गीकरणं करोति। केन करोति, पदद्वारा, ट्रान्स्लेशन् मेथड् द्वारा। यः नियमः कष्टमस्ति तस्य नियमस्य सरलतां सः कृत्वा छात्राणां पुरस्तात् एव स्थापयति। अतः एते सर्वे भवन्ति अस्माकं विधयः एव, गुणाः सन्ति एव। भण्डारकरपद्धत्याः गुणः अत्यन्तं महत्त्वपूर्णभागः अस्ति, बहुवारं प्रश्नं पृच्छति एव। भण्डारकरपद्धत्याः कः समीचीनः गुणः अस्ति, अर्थात् ज्ञाततः अज्ञातं प्रति, पुनश्च स्थूलतः सूक्ष्मं प्रति, एवं प्रकारेण प्रश्नं करोति। कदाचित् अज्ञाततः ज्ञातम् अपि भवति, तस्मिन् स्थाने अस्माकं किञ्चित् ध्यानं दत्वा एव तद् लेखनीयम्। अत्र अस्यां पद्धत्यां के दोषाः सन्ति इत्युक्ते भवन्तः द्रष्टुमर्हन्ति। अत्र उच्चारणं, गति, प्रवाह, साहित्यस्य अभावः परिलक्ष्यते एव। शिक्षकः अत्र किं करोति, केवलम् अत्र ट्रान्स्लेशन् भवति, अतः संस्कृतस्य व्यवहारः तथा न भवति। अतः उच्चारणमपि शब्दानाम् उच्चारणमपि छात्रः तथा न प्राप्नोति। भाषणे, सम्भाषणे अथवा संस्कृतलेखने गतिमपि सः न प्राप्नोति, गतिप्रवाहः अपि सः न प्राप्नोति। समुचितसाहित्यस्य अपि अभावः अपि अत्र परिलक्ष्यते एव। यतोहि अत्र सर्वं ट्रान्स्लेशन् एव भवति। यथा अहम् अत्र यदि एकं विषयं पाठयितुम् इच्छामि, किन्तु तमेव विषयं यदि अहं ट्रान्स्लेशन् कृत्वा वदामि चेत् संस्कृतसाहित्यं प्रति भवतां रुचिः न समागमिष्यति। यदि अहं किं करोमि, संस्कृतकक्षाम् अर्थात् यद् कक्षाम् अहम् अत्र स्वीकरोमि तामेव कक्षां यदि अहं ट्रान्स्लेशन् मेथड् द्वारा वदामि, प्रत्येकं वाक्यं यदि अहं केवलम् अनुवादं कृत्वा वदामि चेत् तत्र किमपि लाभः न भवति। तस्य अनुवादं भवन्तः अपि जानन्ति। अतः संस्कृतं प्रति भवतां तावत् इच्छा अपि न समागमिष्यति। अतः अत्र दोषाः सन्ति, उच्चारणदोषाः समागच्छति। सम्पूर्णभारतवर्षे भवन्तः अपि द्रष्टुमर्हन्ति, नाम कुत्रापि समग्रभारते उच्चारणदोषाः सन्ति। तस्य कारणं किं, ट्रान्स्लेशन् मेथड् द्वारा शिक्षादानं चलति। यथा अस्माकम् उत्कले अपि पश्यन्तु, उत्कले किमस्ति, एतदस्ति अवर्ग्य ज इति वदन्ति सर्वे। अवर्ग्य ज पुनश्च य, एतयोः मध्ये प्रभेदः छात्राः न जानन्ति। सर्वत्र एषा समस्या अस्ति सम्पूर्ण उत्कले। किन्तु अत्र यदा यदा हि भवति, किन्तु वदन्ति जदा यदा हि धर्मस्य। या कुन्देन्दुस्थाने जाकुन्देन्दु वदन्ति। इत्युक्ते कथनस्य अभिप्रायः अस्ति, यतोहि ट्रान्स्लेशन् मेथड् द्वारा वयं सर्वं चालयामः, अतः उच्चारणे शुद्धता आगच्छति, नाम भाषाशिक्षणे गतिमपि तथा न भवति, पुनश्च साहित्यस्य अपि अभावः अत्र दृश्यते। ट्रान्स्लेशन् मेथड् द्वारा चलति, अतः भाषणं तथा च श्रवणस्य विकासः अपि न भवति। केवलं ट्रान्स्लेशन् चलति, शिक्षकः आगच्छति, केवलं मातृभाषायाः प्रयोगं कृत्वा विषयान् वदति, पुनश्च छात्रः अपि तत्सर्वं शृणोति, एवं सर्वं नाम प्रचलति न प्रचल्यमाना प्रक्रिया। इत्युक्ते केवलं भाषणं श्रवणं, संस्कृतस्य व्यवहारः नास्ति, न तु भाषणे संस्कृतं भवति, शिक्षकस्य मुखात् मातृभाषा आगच्छति, छात्राः मातृभाषां शृण्वन्ति। अतः छात्राणां भाषणकौशलस्य विकासं न भवति, पुनश्च श्रवणकौशलस्य विकासं न भवति। पूर्वं वयं भाषणश्रवणकौशलविषये चर्चां कृतवन्तः। तत्र वयम् उक्तवन्तः, यदि अधिकाधिकप्रयोगः नाम श्रवणस्य, संस्कृतभाषायाः श्रवणस्य भवति चेत् छात्रः अपि भाषणस्य अपि दक्षतां प्राप्नोति। अत्र किं करोति, व्याकरण अनुवादस्य उपरि अधिकं बलं ददाति, ट्रान्स्लेशन् निमित्तम् अधिकम् अत्र बलं ददाति, अतः छात्राणाम् अपि तथा विकासः न भवति। एते केचन एव आसन् एव
भण्डारकरपद्धत्याः दोषाः एव गुणान् विषये चर्चां कृतवन्तः, दोषाणां विषये अपि चर्चां कृतवन्तः एव। सम्प्रति केचन प्रश्नाः सन्ति, तेषां प्रश्नानां सम्पर्के एव आलोचनां कुर्मः एव। अत्यन्तमहत्त्वपूर्णप्रश्नाः सन्ति एव। प्रथमः प्रश्नः अस्ति, राधा एका भाषाशिक्षिका, कक्षायां छात्रम् एकां कथां संस्कृतेन वदति, पुनश्च छात्राणां कथां मातृभाषे अनुवादं करोति। एतादृशी पद्धतिः का पद्धतिः भवति? अत्यन्तमहत्त्वपूर्णप्रश्नः अस्ति एव। प्रश्नं करोति अत्र, राधा नाम्ना एका बालिका शिक्षिका अस्ति, सा किं करोति, पञ्चतन्त्रतः एकां कथां श्रावयति, पुनश्च छात्राणाम् अवबोधनाय पुनश्च कथां ट्रान्स्लेशन् एव करोति। अत्र केचन पद्धतयः सन्ति, यथा व्याकरण अनुवादपद्धतिः, हर्वटीयपद्धतिः, पाठ्यपुस्तकपद्धतिः, परम्परागतपद्धतिः। समीचीनम् उत्तरं यदि प्रायः जानन्ति एव, एषा पद्धतिः भवति व्याकरण अनुवादपद्धतिः, इत्युक्ते ट्रान्स्लेशन् मेथड्। सा किं करोति, छात्राणाम् अवबोधनाय ट्रान्स्लेशन् कृत्वा एव विषयं वदति। अग्रे पश्यन्तु, परम्परागतपद्धतिमध्ये किम् आसीत्, अत्र केवलम् एव मौखिककार्यम् अधिकाधिकम् आसीत्, तत्र लेखनकार्यं न्यूनम् आसीत्। हर्वटीयपञ्चपद्धतिः, अत्र तु सर्वा प्रक्रिया चलति एव। सम्यक् उत्तरम् अत्र भवति व्याकरण अनुवादपद्धतिः इति। परवर्ती प्रश्नमस्ति, हलाण्ड् देशात् MS विल्सन् भारतम् आगत्य संस्कृतं पठितुम् इच्छति। पठनात् परं हलाण्ड् वासीनां कृते संस्कृतपुस्तकानां स्वमातृभाषे अनुवादं करोति। एषा विधिः कथ्यते। प्रश्नः अस्ति, हलाण्ड् देशस्य MS विल्सन् महोदयः तत्रस्य जनानां कृते, तत्रस्य नागरिकाणां कृते भारतं समागत्य संस्कृतं पठनात् परं तत्र गत्वा सः किं करोति, नाम हलाण्ड् देशस्य या साहित्यिकपुस्तकानि सन्ति तेषां संस्कृतभाषा अनुवादं करोति। तादृशी प्रक्रिया, तादृशी पद्धतिः कस्य पद्धत्या अन्तर्भुक्ता इति प्रश्नमस्ति एव। हर्वटीयपञ्चपद्धतिः, पाठ्यपुस्तकपद्धतिः, अनुवादपद्धतिः, परम्परागतपद्धतिः। समीचीनविकल्पः जानन्ति, प्रायः अपि सम्यक् उत्तरं लिखितवन्तः, अनुवादपद्धतिः इति भवति। परवर्ती प्रश्नः अस्ति, अधोलिखितेषु का प्राचीनतमा विधिः? अधो ये विधयः सन्ति तासु का प्राचीनतमा विधिः वर्तते? व्याकरण अनुवाद, हर्वटीयपञ्चपद्धतिः, पाठ्यपुस्तकपद्धतिः, प्रत्यक्षपद्धतिः। समीचीनम् उत्तरम् अत्र भवति। अत्र एतत्रयः, यथा हर्वटीय, पाठ्यपुस्तक, प्रत्यक्ष, एतः त्रयः एव भवति, तिस्रः भवन्ति नूतनविधयः एव। किन्तु व्याकरण अनुवादपद्धतिः पुरातनपद्धतिः अस्ति, प्राचीनपद्धतिः अस्ति। प्राचीनपद्धतिषु एव अन्तिमपद्धतिः इति वक्तुमपि पारयामः एव। एतस्य प्रारम्भः नाम मेक्काल् शिक्षातः एव विकासं भवति। भारते एतस्य प्रारम्भः डॉक्टर रामकृष्णगोपालभण्डारकरः एव प्रारम्भं करोति। परवर्ती प्रश्नं पश्यन्तु, कदा भारतीयशिक्षाक्षेत्रे महत् परिवर्तनं जातं? जानीमः एव वयं, अष्टादशशताब्द्याम् एव भारतस्य शिक्षाक्षेत्रे महत् परिवर्तनं जातं, किन्तु भारते 1835 तमवर्षे एव सम्पूर्णरूपेण भारतीयशिक्षाक्षेत्रे परिवर्तनं जातं। तस्य कारणं भारतीय इंग्लिश् मीडियं विद्यालयानाम् एव प्रारम्भः अभवत् एव। तस्मात् कारणात् भारतीयशिक्षाक्षेत्रे किम् अभवत् एव, महत् परिवर्तनं जातं। परवर्ती प्रश्नं पश्यन्तु, गुरुकुलमठेषु कया पद्धत्या शिक्षादानं भवति? गुरुकुलं जानीमः, मठानि जानीमः वयं, तत्र कया पद्धत्या शिक्षादानं प्रचलति? व्याकरण अनुवादपद्धतिः, हर्वटीयपद्धतिः, पाठ्यपुस्तकपद्धतिः, परम्परागतपद्धतिः। इदानीमपि भवन्तः यदि प्राचीनगुरुकुलेषु गच्छन्ति अथवा काशीस्थ मठेषु गच्छन्ति, तत्रापि इदानीं नूतनपद्धत्याः प्रयोगः न भवति। तत्रापि इदानीं मौखिकपद्धतिः चलति, तत्रापि इदानीं पारम्परिकरूपेण एव शिक्षादानं चलति। कण्ठस्थीकरणप्रक्रिया इदानीमपि तत्र सक्रियः अस्ति। अतः अत्र सम्यक् उत्तरं भवति पारम्परिकपद्धतिः इति। सम्यक् उत्तरम् अत्र भवति पारम्परिकपद्धतिः। गुरुकुलमठेषु पारम्परिकपद्धतिद्वारा एव शिक्षादानम् अस्माकं प्रचलति इदानीमपि। मित्राणि, अद्यतन यः विषयः आसीत् तदेव आसीत् अस्माकं व्याकरण अनुवादपद्धतिः अथवा भण्डारकरपद्धतिविषये। आशा करोमि एतस्मिन् विषये सम्यक् रूपेण भवन्तः अपि चर्चासत्रभागं गृहीतवन्तः। यदि वीडियो सम्यक् अस्ति अन्यैः साकमपि शेर् कर्तुमपि अर्हन्ति। मिलामः मित्राणि पुनरेकवारम् एकस्मिन् नूतनसत्रे, तत्र इतोपि अन्यविषयेषु अपि चर्चां कुर्मः। तावत्पर्यन्तं विरमामि मित्राणि।
जयतु भारतं वदतु संस्कृतं वन्दे मातरम्। धन्यवाद मित्राणि।